दामोदराष्टकम् नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियो लूकला धावमानं परामृष्टमत्यन्ततो धृत्यगोप्या रुदन्तं मुहुर्नेत्रयुग्मं रजन्त्यं करां भोजयुग्मेन सादङ्गनेत्रं मुहुः श्वासकम्ब त्रिरेखाङ्गकण्ठस्थितग्रैव दामोदरं भक्तिपथम् इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्दमाख्यापयन्दं तदीयेषिदज्ञेषु भक्तैर्जित्वं पुनः प्रेमतस्तं सदा वृत्तिवन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणेहं इदं, इदं ते गोपालपालं। सदा मे मनस्या विरास्तां किमन्यै इदं ते मुखां भोजमत्यन्तनीलैर्वृदं कुन्दलैः स्निग्धरक्तैश्च गोप्या मुहुचुम्बितं बिम्बरक्ताधरं मे मनः स्वाभिरास्तामलं लक्षलाभये नमो देव दामोदरानन्दविष्णो प्रसीदप्रभो दुःखजालाब्धिमग्नं कृपा दृष्टिवृष्ट्यादिदीनं बतानु गृहाणे श मामज्ञमेद्यक्षिदृश्या कुबेरात्मजौ बद्धमूतैव यद्वत् त्वया मोचितौ भक्तिभाजौ कृदौ च तथा प्रेमभक्तिं स्वतां मे प्रयच्छ नमोक्षे गृहो मेऽस्ति दामोदरेहा नमस्ते स्तु स्फुरदीप्तिधाम्ने त्वदीयोदरायाध विश्वस्य धाम्ने नमो राधिकायै त्वदीयप्रियायै नमो नन्दलीलाय देवाय तुभ्यम्